मित्राणि अद्य अल्पाहारार्थं वयं न्यू मद्रास् होटेल् अत्र आगतवन्तः। आगच्छन्तु कथमस्ति इति पश्यामः। हाय్ नमस्ते मित्राणि, अद्य अल्पाहारार्थं बहिः आगतवन्तः। सत्यमहं देहल्याम् अस्मि। दक्षिणभारतीयः भूत्वा अहम् इदानीं देहल्यां पुनः दक्षिणभारतीय उपहारगृहे अस्मि। अत्र पश्यन्तु साम्भार् अपि इदानीम् आगतमस्ति। प्लाटर् एकम् आर्डर् कृतम्, इतोपि तद् नागतम्। अस्तु, तावत् साम्बार् किञ्चित् टेस्ट् करोमि कथमस्ति रुचिः। अद्भुतं, सम्यक् अस्ति। पश्यामः। अस्तु, अस्माकं प्लाटर् आगतमस्ति। पश्यामः इदानीम्। अत्र दोसा अस्ति, इड्ली अस्ति, उत्तपम् अस्ति। पश्यन्तु, अत्र वडा वर्तते। एतदस्ति मधुरमपि अस्ति। इड्लीं खादामि। सम्यक् अस्ति। अत्रापि वर्तते। अत्र विशेषः वर्तते, प्रायः पोङ्गल् दत्तमस्ति अत्र। आम्। अस्तु, आस्वादयामः।